यदा सृष्टं जगत्सर्वं तदा लोकपितामहः चतुर्वेदसमायुक्तं शाश्वतं धर्ममादिशत्। किं सत्कर्म किमध्यात्मं यदि विज्ञातुमर्हति। सर्वशास्त्रेषु ग्रन्थेषु प्रमाणं परमं श्रुतिः। अस्पष्टं च कदा स्पष्टं तत्त्वज्ञानविवेचनम्। अन्यत्र लभ्यते किन्तु प्रमाणं परमं श्रुतिः। आर्षग्रन्थेषु सर्वेषु श्रुतिप्रामाण्यमेव च। सर्वतः सारमादद्यान् निजकल्याणहेतवे। शुष्कवादरताः केचिन् नान्यदस्तीति वादिनः। सर्वे ते विलयं यान्ति मिथ्या कलहकारिणः। नास्तिका वेदनिन्दकाः पाखण्डा वेददूषकाः। एते सर्वे विनश्यन्ति मिथ्याचारप्रवर्तकाः। यज्ञदानतपः कर्म स्वाध्यायनिरतो भवेत्। एष एव हि श्रुत्युक्तः सत्यधर्मः सनातनः। एष आदेशः, एष उपदेशः, एतदनुशासनम्। एवम् अनुशासितव्यम्, एवम् उपासितव्यम्। यज्ञधर्मं चरामि, दानधर्मं चरामि, तपोधर्मं चरामि, कर्मधर्मं चरामि, स्वाध्यायधर्मं चरामि। पुनरपि यज्ञधर्मं चरामि, पुनरपि दानधर्मं चरामि, पुनरपि तपोधर्मं चरामि, पुनरपि कर्मधर्मं चरामि, पुनरपि स्वाध्यायधर्मं चरामि। पुनः पुनरपि यज्ञधर्मं चरामि, पुनः पुनरपि दानधर्मं चरामि, पुनः पुनरपि तपोधर्मं चरामि, पुनः पुनरपि कर्मधर्मं चरामि, पुनः पुनरपि स्वाध्यायधर्मं चरामि। सत्यं शरणं गच्छामि, सत्यधर्मं शरणं गच्छामि, सत्यधर्मसङ्घं शरणं गच्छामि, सत्यं शरणं गच्छामि, सत्यधर्मं शरणं गच्छामि, सत्यधर्मसङ्घं शरणं गच्छामि, सत्यं शरणं गच्छामि, सत्यधर्मं शरणं गच्छामि, सत्यधर्मसङ्घं शरणं गच्छामि।